सख्यानि जानते भद्रेषां लक्ष्मीर्निहिलादिवाचे सलिलानि दक्षत्येकपदे द्विपदे स चतुष्पदे अष्टापदे नवपदे बभूवो वशे सहस्राक्षरपरमेभ्यो ओमन् राजाय प्रसय्यसाहिने नमो वयं वैश्वराय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वैश्रवणो ददातु कुबेराय वैश्रवणाय महाराजाय नमः पर्याप्त्य अनन्तरायाय सर्वस्तोमो रात्र उत्तमः सर्वस्याप्ते सर्वस्य युते सर्वमेव तेनाप्नोति सर्वं जयते यो वेदादो सर्वप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतेरस्य जगतस्य ॐ स्वस्ति स्वजाभ्यः परिपालयन्ताम् न्यायेन मार्गेण महिं महिषाः गो ब्राह्मणेभ्यः शुभमस्तु नित्यम् लोकाः समस्ताः सुखिनः भवन्तु समस्तसन्मङ्गलानि भवन्तु काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं शोकरहितः सज्जनाः सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः अधनाः सुधनाः सन्तु जीवन्तु शरदां शतम् सुंदरी श्री कालिकाम्बायै नमः वीरोऽप्यमङ्गलीलानन्दरामाञ्जलिं समयामि।